श्री महागौरी स्तोत्रम्। श्वेते वृषि समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। ओम नमो भगवती महागौरी वृषारूढ़े श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढ़ा श्वेतांबरधरा शुचिः
महागौरी शुभं दध्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्कणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी
वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां
सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं
सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्।
पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी
रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहं सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहं त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं
कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम् पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं
धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम् त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम् ओंकारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम् सुखशान्तिदात्रीं
धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओंकारः पातु शीर्षे मां, ह्रीं बीजां मां हृदये, क्लीं बीजां सदा पातु नभोगृहो च पादयो, ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने, सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा, प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी, त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां, त्वं बुद्धिश्चेतना धृतिः, त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते, आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे, लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी, करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे, प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते, जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी, त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः, महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं, पूर्णेन्दुनिभां गौरीं सोमवक्रस्थितां अष्टां दुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां, प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां, सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्।
त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनी वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजां मां हृदये क्लीं बीजां सदा पातु नभोगृहो च पादयो ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दध्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं पूर्णेन्दुनिभां गौरीं सोमवक्त्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः
ओङ्कारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभोगृहो च पादयो, ललाटकर्णो हुं बीजं पातु महागौरी मां नेत्रघ्राणौ, कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ। नमस्ते परमेशानि ब्रह्मरूपे सनातने, सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते। न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा, प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते। अनादिपरमा विद्या देहिनां देहधारिणी, त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते। त्वं बीजं सर्वभूतानां, त्वं बुद्धिश्चेतना धृतिः, त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते। त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते, आत्मानं परमात्मापि महागौरी नमोऽस्तुते। दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे, लोकानां तापसंहर्ते महागौरी नमोऽस्तुते। त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी, करालवदने काली महागौरी नमोऽस्तुते। प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे, प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते। त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते, जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते। शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी, त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते। श्वेते वृषि समारूढा श्वेतांबरधरा शुचिः, महागौरी शुभं दध्यान् महादेव प्रमोददा। ॐ नमो भगवती महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। या देवी सर्वभूतेषु महागौरी रूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां, सिंहारूढां चतुर्भुजां महागौरीं यशस्वनीं, पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टां दुर्गां त्रिनेत्रां, वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहम्। पट्टाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां, मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां, प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहिनीं, कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्तां, सर्वसङ्कटहन्त्री त्वं धनेश्वरप्रदायिनी, ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रीं धनधान्यप्रदायिनीं, डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं, वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभोगृहो च पादयो,
ललाटकर्णो बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुको फट् पातु स्वाहा मां सर्ववदनौ नमस्ते परमेशानि ब्रह्मरूपे सनातने सुरासुरजगद्वन्द्ये महागौरी नमोऽस्तुते न ते प्रभावं जानन्ति ब्रह्माद्यास्त्रिदशेश्वरा प्रसीद जगतां माद्ये महागौरी नमोऽस्तुते अनादिपरमा विद्या देहिनां देहधारिणी त्वमेवासि जगद्वन्द्ये महागौरी नमोऽस्तुते त्वं बीजं सर्वभूतानां त्वं बुद्धिश्चेतना धृतिः त्वं प्रबोधस्य निद्रा च महागौरी नमोऽस्तुते त्वामाराध्य महेशोऽपि कृतकृत्यं हि मन्यते आत्मानं परमात्मापि महागौरी नमोऽस्तुते दुर्वृत्तवृत्तसंहर्ते पापपुण्यफलप्रदे लोकानां तापसंहर्ते महागौरी नमोऽस्तुते त्वमेका सर्वलोकानां सृष्टिस्त्यन्तकारिणी करालवदने काली महागौरी नमोऽस्तुते प्रपन्नार्तिहरे मातः सुप्रसन्नमुखाम्बुजे प्रसीद परमे पूर्णे महागौरी नमोऽस्तुते त्वमाश्रयन्ति ये भक्त्या यान्ति चाश्रयतां तु ते जगतां त्रिजगद्धात्री महागौरी नमोऽस्तुते शुद्धज्ञानमयी पूर्णे प्रकृतिः सृष्टिभाविनी त्वमेव मातर्विश्वेशि महागौरी नमोऽस्तुते।